अपवित्र पवित्रोऽवं सर्वावस्थाङ्गतोऽपि वं यस्मरेत् पुण्डरीकाक्षं सबाह्यभ्यन्तरशुचिः नारायणं पद्मभुवं वसिष्ठं चिञ्च तत्पुत्रपराचरं च संसुकं गौडपदं महन्तं गोविन्दयोगेन्द्रनाथस्य शिष्यम् श्रीशङ्करं शिष्य तन्त्रोटकमार्तिककारमन्यन् अस्मद्गुरुं सन्ततिमानतोऽस्मि स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यौ कृतौ वन्दे भगवन्तौ पुनः पुनः यद्वारे निखिलानि लिम्पपरिषत् सिद्धिं विदत्ते निशं श्रीमत्श्रीलसितं जगद्गुरुपदम् आत्मात्मां तृप्तिं गतः लोकज्ञानप्रयोगपाठमधुरं श्रीशङ्करं सर्वदं ब्रह्मानन्दं सरस्वतीं च विश्वेश्वरं ध्यायामि ज्योतिर्मयम्। ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ గురుభ్యో నమః.